गणानां त्वा गणपतिं गणपतिगुं हवामहे गणपतिमिति गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् उपमश्रवस्तममित्युपमश्रवः तमम् ज्येष्ठराजं ब्रह्मणाम् ज्येष्ठराजमिति ज्येष्ठराजं ब्रह्मणां ब्रह्मणः ब्रह्मणस्पते पत आनः न शृण्वन्नोतिभिः ऊतिभिः सीदा ऊतिभिरिद्योतिभिः सीदसादनं सादनमिति सादनम् ॐ श्री महागणाधिपतये नमः ॐ श्री महासरस्वत्यै नमः ॐ श्री गुरुभ्यो नमः हरिः ॐ पृथ्वी स्वाहा स्वाहान्तरिक्षाय अन्तरिक्षाय स्वाहा स्वाहा दिवे दिवे स्वाहा स्वाहा सम्प्लोष्यते सम्प्लोष्यते स्वाहा सम्प्लोष्यत इति सम्प्लोष्यते स्वाहा सम्प्लवमानाय सम्प्लवमानाय स्वाहा सम्प्लवमानायेति सम्प्लवमानाय स्वाहा सम्प्लुताय सम्प्लुताय स्वाहा सम्प्लुतायेति सम्प्लुताय स्वाहा मेघायिष्यते मेघायिष्यते स्वाहा स्वाहा मेघायते मेघायते स्वाहा मेघायत इति मेघायते स्वाहा मेघिताय मेघिताय स्वाहा स्वाहा मेघाय मेघाय स्वाहा स्वाहा निहाराय निहाराय स्वाहा स्वाहा निहाकायै निहाकायै स्वाहा निहाकाय इति निहाकायै स्वाहा प्रासचाय प्रासचाय स्वाहा स्वाहा प्रचलाकायै प्रचलाकायै स्वाहा प्रचलाकाय इति प्रचलाकायै स्वाहा विद्योतिष्यते विद्योतिष्यते स्वाहा विद्योतिष्यत इति विद्योतिष्यते स्वाहा विद्योतमानाय विद्योतमानाय स्वाहा विद्योतमानायेति विद्योतमानाय स्वाहा संविद्योतमानाय संविद्योतमानाय स्वाहा संविद्योतमानायेति संविद्योतमानाय स्वाहा स्तनयिष्यते स्तनयिष्यते स्वाहा स्वाहा स्तनयते स्तनयते स्वाहा स्वाहोग्रम् उग्रस्तनयते स्तनयते स्वाहा स्वाहा वर्षिष्यते वर्षिष्यते स्वाहा स्वाहा वर्षते वर्षते स्वाहा स्वाहा
अभिवर्षते अभिवर्षते स्वाहा अभिवर्षत इत्यभिवर्षते स्वाहा परिवर्षते परिवर्षते स्वाहा परिवर्षत इति परिवर्षते स्वाहा संवर्षते संवर्षते स्वाहा संवर्षत इति संवर्षते स्वाहानुवर्षते अनुवर्षते स्वाहा अनुवर्षत इत्यनुवर्षते स्वाहा शीकायिष्यते शीकायिष्यते स्वाहा स्वाहा शीकायते शीकायते स्वाहा शीकायत इति शीकायते स्वाहा शीकिताय शीकिताय स्वाहा स्वाहा प्रोशिष्यते प्रोशिष्यते स्वाहा स्वाहा पृष्णते पृष्णते स्वाहा स्वाहा परिपृष्णते परिपृष्णते स्वाहा परिपृष्णत इति परिपृष्णते स्वाहोद्ग्रहीष्यते उद्ग्रहीष्यते स्वाहा उद्ग्रहीष्यत इत्युद्गृहीष्यते स्वाहोद्गृह्णते उद्गृह्णते स्वाहा उद्गृह्णत इत्युद्गृह्णते स्वाहोद्गृहीताय उद्गृहीताय स्वाहा उद्गृहीतायेत्युद्गृहीताय स्वाहा विप्लोष्यते विप्लोष्यते स्वाहा विप्लोष्यत इति विप्लोष्यते स्वाहा विप्लवमानाय विप्लवमानाय स्वाहा विप्लवमानायेति विप्लवमानाय स्वाहा विप्लुताय विप्लुताय स्वाहा विप्लुतायेति विप्लुताय स्वाहा तप्स्यते आतप्स्यते स्वाहा आतप्स्यत इत्यातप्स्यते स्वाहा तपते आतपते स्वाहा आतपत इत्यातपते स्वाहोग्रम् उग्रमातपते आतपते स्वाहा आतपत इत्यातपते स्वाहर्घ्यः अर्घ्यः स्वाहा अर्घ्य इत्यर्घ्यः स्वाहा यजुर्भ्यः यजुर्भ्यः स्वाहा यजुर्भ्य इति यजुर्भ्यः स्वाहा सामभ्यः सामभ्यः स्वाहा सामभ्य इति सामभ्यः स्वाहाङ्गिरोभ्यः अङ्गिरोभ्यः स्वाहा अङ्गिरोभ्य इत्यङ्गिरः स्वाहा वेदेभ्यः वेदेभ्यः स्वाहा स्वाहा गाथाभ्यः गाथाभ्यः स्वाहा स्वाहा नाराशकंसेभ्यः नाराशकंसेभ्यः स्वाहा स्वाहा रैभीभ्यः रैभीभ्यः स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा दत्तपदे स्वाहा स्वाहा दन्तकाय अदन्तकाय स्वाहा स्वाहा प्राणिने प्राणिने स्वाहा
प्राणाय स्वाहा स्वाहा मुखवते मुखवते स्वाहा मुखवत इति मुखवते स्वाहा मुखाय मुखाय स्वाहा स्वाहा नासिकाय नासिकवते स्वाहा नासिकवत इति नासिकावते स्वाहा नासिकाय नासिकाय स्वाहा स्वाहा क्षण्वते अक्षण्वते स्वाहा अक्षण्वत इत्यक्षण्वते स्वाहा नक्षिकाय अनक्षिकाय स्वाहा स्वाहा कर्णिने कर्णिने स्वाहा स्वाहा कर्णकाय अकर्णकाय स्वाहा स्वाहा शीर्षण्वते शीर्षण्वते स्वाहा शीर्षण्वत इति शीर्षण्वते स्वाहा शीर्षकाय अशीर्षकाय स्वाहा स्वाहा पद्वते पद्वते स्वाहा पद्वत इति पद्वते स्वाहा पादकाय अपादकाय स्वाहा स्वाहा प्राणदे प्राणदे स्वाहा प्राणद इति प्राणदे स्वाहा प्राणदे अप्राणदे स्वाहा अप्राणद इत्यप्राणदे स्वाहा वदते वदते स्वाहा स्वाहा वदते अवदते स्वाहा स्वाहा पश्यते पश्यते स्वाहा स्वाहा पश्यते अपश्यते स्वाहा स्वाहा शृण्वते शृण्वते स्वाहा स्वाहा शृण्वते अशृण्वते स्वाहा स्वाहा मनस्विने मनस्विने स्वाहा स्वाहा मनसे अमनसे स्वाहा स्वाहा रेतस्विने रेतस्विने स्वाहा स्वाहा रेतस्काय अरेतस्काय स्वाहा अरेतस्कायेत्यरेतः काय स्वाहा प्रजाभ्यः प्रजाभ्यः स्वाहा प्रजाभ्य इति प्रजाभ्यः स्वाहा प्रजननाय प्रजननाय स्वाहा प्रजननायेति प्रजननाय स्वाहा लोमवते लोमवते स्वाहा लोमवत इति लोमवते स्वाहा लोमकाय अलोमकाय स्वाहा स्वाहा त्वचे त्वचे स्वाहा स्वाहा त्वक्काय अत्वक्काय स्वाहा स्वाहा चर्मण्वते चर्मण्वते स्वाहा चर्मण्वत इति चर्मण्वते स्वाहा चर्मकाय अचर्मकाय स्वाहा स्वाहा लोहितवते लोहितवते स्वाहा लोहितवत इति लोहितवते स्वाहा लोहिताय अलोहिताय स्वाहा स्वाहा मागुंसन्वते मागुंसन्वते स्वाहा मागुंसन्वत इति मागुंसन्वते स्वाहा मागुंसकाय अमागुंसकाय स्वाहा स्वाहा
स्नावभ्यः स्नावभ्यः स्वाहा स्नावभ्य इति स्नावभ्यः स्वाहा स्नावकाय अस्नावकाय स्वाहा स्वाहा स्थन्वते अस्थन्वते स्वाहा अस्थन्वत इत्यस्थन्वते स्वाहा नस्थिकाय अनस्थिकाय स्वाहा स्वाहा मज्जन्वते मज्जन्वते स्वाहा मज्जन्वत इति मज्जन्वते स्वाहा मज्जकाय अमज्जकाय स्वाहा स्वाहाङ्गिने अङ्गिने स्वाहा स्वाहानङ्गाय अनङ्गाय स्वाहा स्वाहात्मने आत्मने स्वाहा स्वाहात्मने अनात्मने स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा कस्त्वा त्वायुनक्ति युनक्ति सः सत्वा त्वायुनक्तु युनक्तु विष्णुः विष्णुस्त्वा त्वायुनक्तु युनक्त्वस्य अस्य यज्ञस्य अर्ध्यै मह्यम् मह्यगुं सन्नत्यै सन्नत्या अमुष्मै सन्नत्या इति सन्नत्यै अमुष्मै कामाय कामायायुषे आयुषे त्वा प्राणाय प्राणाय त्वा प्राणायेति प्राणाय त्वा पानाय अपानाय त्वा अपानायेत्यपानाय त्वा व्यानाय व्यानाय त्वा व्यानायेति विअनाय त्वा व्युष्ट्यै व्युष्ट्यै त्वा व्युष्ट्या इति विवृष्ट्यै त्वा रय्यै रय्यै त्वा राधसे राधसे त्वा घोषाय घोषाय त्वा पोषाय पोषाय त्वा आराद्घोषाय आराद्घोषाय त्वा आराद्घोषायेत्याराद्घोषाय त्वा प्रच्युत्यै प्रच्युत्यै त्वा प्रच्युत्या इति प्राच्युत्यै त्वेति त्वा अग्नये गायत्राय गायत्राय त्रिवृते त्रिवृते राथन्तराय त्रिवृत इति त्रिवृते राथन्तराय वासन्ताय राथन्तरायेति राथन्तराय वासन्ताय अश्वाकपालः अश्वाकपाल इन्द्राय अश्वाकपाल इत्यष्टाकपालः इन्द्राय त्रैष्टुभाय त्रैष्टुभाय पञ्चदशाय पञ्चदशाय वारुहताय पञ्चदशायेति पञ्चदशाय वारुहताय ग्रैष्माय ग्रैष्मायैकादशकपालः एकादशकपालो विश्वेभ्यः एकादशकपाल इत्येकादश कपालः विश्वेभ्यो देवेभ्यः देवेभ्यो जागतेभ्यः जागतेभ्यः सप्तदशेभ्यः सप्तदशेभ्यो वै रूपेभ्यः सप्तदशेभ्य इति सप्तदशेभ्यः
वैरूपेभ्यो वार्षिकेभ्यः वार्षिकेभ्यो 12 कपालः 12 कपालो मित्रावरुणाभ्याम् 12 कपाल इति 12 कपालः मित्रावरुणाभ्यामानुष्टुभाभ्याम् मित्रावरुणाभ्यामिति मित्रावरुणाभ्याम् आनुष्टुभाभ्यामेकविपुंसाभ्याम् आनुष्टुभाभ्यामित्यानुः एकविपुंसाभ्याम् वैराजाभ्याम् एकविपुंसाभ्यामित्येकविपुंसाभ्याम् वैराजाभ्याम् शारदाभ्याम् शारदाभ्याम् पयस्या बृहस्पतये बृहस्पतये पाङ्गाय तृणवाय तृणवाय शाक्पराय तृणवायेति त्रिनवाय शाक्पराय हैमन्तिकाय हैमन्तिकाय चरुः चरुः सवित्रे सवित्र आदिच्छन्दसाय आदिच्छन्दसाय त्रयस्त्रिपुंसाय आदिच्छन्दसायेत्यादि छन्दसाय त्रयस्त्रिपुंसाय रैवताय त्रयस्त्रिपुंसायेति त्रयः त्रिपुंसाय रैवताय शैशिराय शैशिराय 12 कपालः 12 कपालोदित्यै 12 कपाल इति 12 कपालः आदित्यै विष्णुपत्न्यै चरुः विष्णुपत्न्या इति विष्णुपत्न्यै चरुरग्नये अग्नये वैश्वानराय वैश्वानराय 12 कपालः 12 कपालोऽनुमत्यै 12 कपाल इति 12 कपालः अनुमत्यै चरुः अनुमत्या इत्यनुमत्यै चरुः कायः काय एककपालः एककपाल इत्येकः कपालः यो वै वा अग्नौ अग्निः अग्निः प्रह्रियते प्रह्रियते यः प्रह्रियत इति प्रह्रियते यश्च सोमः सोमो राजा तयोरेषः एष आदिथ्यम् यदग्निशोमीयः अग्निशोमीयोऽथा अग्निशोमीय इत्यग्निशोमीयः अथैषः एष रुद्रः रुद्रो यः यश्चीयते शीयते यत् सञ्चिते ग्नौ सञ्चित इति सञ्चिते अग्नावेतानि एतानि हवीगुंषिना निर्वपेदेषः निर्वपेदिति निःवपेत् एष एव रुद्रः रुद्रो शान्तः अशान्त उपोत्थाय उत्थाय प्रजाम् पशून् प्रजामिति प्राजाम् पशून् अभिमन्येत यत् सञ्चिते ग्नौ सञ्चित इति सञ्चिते अग्नावेतानि
एतानि हवीगुंषि हवीगुंषि निर्वपति भागधेयेन निर्वपतीति निवपति भागधेयेनैव भागधेयेनेति भागधेयेन एवैनम् येन गुंशगुंसति शमयति नास्य अस्य रुद्रः रुद्रो शान्तः अशान्त उपोत्थाय प्रजाम् उत्थाय प्रजाम् पशून् प्रजामिति प्राजाम् पशूनभिमन्यते मन्यते दश हवीगुंषि भवन्ति नव वै पुरुषे प्राणानाभिः प्राणा इति प्राणाः नाभिर्दशमी प्राणानेव प्राणानिति प्राणान् एव यजमाने दधात्यथो अथो दशाक्षरा अथो इत्यथो दशाक्षरा विराट् दशाक्षरेति दशाक्षरा विराडन्नम् विराडिति विराट् अन्नम् विराट् विराडिति विराट् विराज्येव विराजीति विराजी एवान्नाद्ये प्रति अन्नाद्य इत्यन्नाद्ये प्रतिष्ठति ऋतुभिः ऋतुभिर्युतुभिः वा एष छन्दोभिः स्तोमैः छन्दोभिरिति छन्दःभिः स्तोमैः पृष्ठैश्चेतव्यः चेतव्य इत्याहो आहुर्यत् एतानि हवीगुंषि निर्वपत्युतुभिः निर्वपतीति निवपति ऋतुभिरित्युतुभिः एवैनम् एनम् छन्दोभिस्तोमैः छन्दोभिरिति छन्दःभिः स्तोमैः पृष्ठैश्चिनुते दिशः सुषुवाणेनाभिजित्याः अभिजित्या इत्यभिजित्याः इत्याहुः आहुर्यत् एतानि हवीगुंषि निर्वपति दिशाम् निर्वपतीति निवपति दिशामभिजित्या एतया अभिजित्या इत्यभिजित्यै एतया वै वा इन्द्रम् देवाः अयाचयन् तस्मादिन्द्रसवः एतया इन्द्रसव इतीन्द्रसवः एतया मनुम् तस्मान्मनुसवः मनुसवो यथा मनुसव इति मनुसवः यथेन्द्रः इन्द्रो देवानां यथा
यथा मनुः मनुर्मनुष्याणाम् मनुष्याणामेवम् एवं भवति भवति यः य एवं विद्वान् विद्वानेतया एतयेष्या इष्या यजते दिग्वतीः दिग्वतीः पुरोनुवाक्याः दिग्वतीरिति दिग्वतीः पुरोनुवाक्या भवन्ति पुरोनुवाक्या इति पुरः अनुवाक्याः भवन्ति सर्वासाम् दिशामभिजित्यै अभिजित्या इत्यभिजित्यै यः प्राणतः प्राणतो निमिषतः प्राणत इति प्राणतः निमिषतो महित्वा निमिषत इति निमिषतः महित्वैकः महित्वेति महित्वा एक इद्राजा राजा जगतः जगतो बभूव बभूवेति बभूव य ईशे अस्य द्विपदः द्विपदश्चतुष्पदः द्विपद इति द्विपदः चतुष्पदः कस्मै चतुष्पद इति चतुः पदः कस्मै देवाय हविषा विधेमेति विधेम उपयाम गृहीतोऽसि उपयाम गृहीत इत्युपयाम गृहीतः असि प्रजापतये त्वा प्रजापतय इति प्रजापतये त्वा दुष्टं गृह्णामि तस्य ते द्योर्महिमा नक्षत्राणि रूपमादित्यः आदित्यस्ते ते तेजः तस्मै त्वा महिम्ने प्रजापतये स्वाहा प्रजापतय इति प्रजापतये स्वाहेति स्वाहा आत्मदा बलदाः आत्मदा इत्यात्मदाः बलदा यस्य बलदा इति बलदाः यस्य विश्व उपासते प्रशिषम् उपासत इत्युपासते प्रशिषं यस्य प्रशिषमिति प्राशिषम् यस्य देवाः इति देवाः यस्य छायामृतम् अमृतं यस्य मृत्युः कस्मै देवाय हविषा विधेमेति विधेम उपयाम गृहीतोऽसि उपयाम गृहीत इत्युपयाम गृहीतः असि प्रजापतये त्वा प्रजापतय इति प्रजापतये त्वा दुष्टं गृह्णामि तस्य ते पृथिवी महिमौषधयो वनस्पतयः
वनस्पतयो रूपम् रूपमग्निः अग्निस्ते ते तेजः तेजस्तस्मै तस्मै त्वामहिम्ने महिम्ने प्रजापतये प्रजापतये स्वाहा प्रजापतय इति प्रजापतये स्वाहेति स्वाहा ब्रह्मन् ब्रह्मन् ब्राह्मणः ब्राह्मणो ब्रह्मवर्चसी ब्रह्मवर्चसी जायताम् ब्रह्मवर्चसीति ब्रह्मवर्चसी जायताम् अस्मिन् राष्ट्रे राजन्यः राजन्यविषव्यः इषव्यः शूरः शूरो महारथः महारथो जायताम् महारथ इति महारथः जायताम् दोग्ध्री धेनुः धेनुर्वोढा वोढानड्वान् अनड्वानाशुः आशुः सप्तिः सप्तिः पुरन्धिः पुरन्धिर्योषा योषा जिष्णुः जिष्णुरथेष्ठाः रथेष्ठा सभेयः रथेष्ठा इति रथे स्वाहा सभेयो युवा युवा अस्य यजमानस्य वीरः वीरो जायताम् निकामे निकामेनः निकामे निकाम इति निकामे नः पर्जन्यः पर्जन्यो वर्षतु फलिन्यः फलिन्यो नः न ओषधयः पच्यन्ताम् योगक्षेमो नः योगक्षेम इति योगक्षेमः न कल्पतामिति कल्पताम् श्रियकान्ताय कल्याणनिधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम्। No.